वासुदेवं ऋषिकेशं वामनं जलशायिनं जनार्दनं हरिं कृष्णं श्रीवक्षं गरुडध्वजं वराहं पुण्डरीकाक्षं नृसिंहं नरान्तकम् अव्यक्तं शाश्वतं विष्णुम् अनन्तम् अजमव्ययम् नारायणं गदाध्यक्षं गोविन्दं कीर्तिवाचनम् गोवर्धनोदरं देवं भूधरं भुवनेश्वरं वेतारं यज्ञपुरुषं यज्ञेशं यज्ञवाहकम् चक्रपाणिं गदापाणिं शङ्खपाणिं नरोत्तमम् वैकुण्ठं दुष्टदमनं भूगर्भं पीतवासनं त्रिविक्रमं त्रिकालाज्ञं त्रिमूर्तिं नन्दकेश्वरं रामं हयग्रीवं भीमं रौद्रं भवोद्भवम् श्रीपदीं श्रीधरं श्रीशं मङ्गलं मङ्गलायुधम् दामोदरं दमोपेदं केशवं केशीसूदनं वरेण्यं वरदं विष्णुम् आनन्दं वसुदेवजम्